नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारत बांग्लादेश सीमाप्रदेशेषु अनधिकृत आगमनं निरोद्धुं नूतना पद्धतिः भारतराष्ट्रम् आविष्करोति। प्रश्नसङ्कीर्णायां सीमारथ्यायां विषसर्पाणां नक्राणां च आवासं सज्जीकृत्य एव अनधिकृतप्रवेशनं निरोद्धुं सर्वकारः यत्नं करोति। वृत्तिं निर्माय रथ्यायाः उभयतः असम्भाव्यमानासु सत्सु एव एषः निर्णयः सर्वकारेण स्वीक्रियते। 96,400 किलोमीटर् सीमायां 75,100 किलोमीटर् नदीभिः पल्लुलैः च समावृतेषु देशेषु एव ईदृशी नूतना पद्धतिः आविष्करोति। आसु रथ्यासु अनधिकृतप्रवेशनम् उन्मादकवस्तूनाम् आनयनं च निरोद्धुं सैनिकाः अप्रभाविताः इति हेतोः एव सीमासुरक्षासङ्घः BSF ईदृशी पद्धतिः आविष्करोति। एथनोल् इति वादाधिष्ठित पाचकयन्त्राणाम् आगमनं भारतराष्ट्रे सर्वत्र पाकशालाम् आगच्छेत् इति पठनं सुगमरीत्या पुरोगच्छति इति केन्द्रभक्ष्यमुख्यसचिवः सञ्जीव् चोप्रा LPG केन्द्रीकृतघटनायाः बहिरागन्तुं राष्ट्रम् अभिलषति। अस्य आग्रहपूर्तीकरणार्थमेव एथनोल् वातकस्य आविर्भावः पाकशालायां प्रवर्तनसज्जं करिष्यतीति स्वयं प्रस्तौत्। एथनोल् कुक्टोप् इति नामकरणं कृतस्य अस्य पाचकसंविधाने एथनोल् द्रावक इन्धनं प्रत्यक्षतया पाकार्थम् उपयुज्यते। LPG वैद्युतिं च विना लघुसंभरण्याम् इन्धनं सज्जीकृत्य पाकार्थं सज्जीकरिष्यति। वायोः मलिनीकरणं न्यूनीकर्तुं च अनेन शक्यते। धन्यवादः।